अन्यावतारनिकरेषु अनिरीक्षितं ते भूमातिरेकमभिवीक्ष्य तदाघमोक्षे ब्रह्मा परीक्षितुमनाः सपरोक्षभावं निन्येथवसकगणान् प्रवितत्यमायां वत्सानवीक्ष्य विवशे पशुपोत्करे तान् आनेतु काम इव धातृमतानुवर्ती त्वं सामि भुक्तकबलो गतवांस्तदानी भुक्तां तिरोदितः सरोजभवः कुमारान् वत्सायितस्तदनु गोपगणायितस्त्वं शिक्यादिभाण्डमुरलीगवलादिरूपः प्राग्वद्विहृत्य विपिनेषु चिराय सायं त्वं माययाथ बहुधा व्रजमाययाथ त्वामेव शिक्यगवलादिमयं दधानो भूयस्त्वमेव पशुवत्सकबालरूपः गोरूपिणीभिः अपि गोपवधूमयीभिः आसादितोऽसि जननीभिः अतिप्रहर्षात् जीवं हि कञ्चिदभिमानवशात् स्वकीयं मत्वा तनूज इति रागभरं वहन्त्यः आत्मानमेव तु भवन्तम् अवाप्य सूनुं प्रीतिं ययुः न कियतीं वनिताश्च गावः एवं प्रतिक्षण विजृम्भितहर्षभार निःशेषगोपगण लालितभूरिमूर्तिं त्वामग्रजोऽपि बुबुधे किल वत्सरान्ते ब्रह्मात्मनोरपि महान् युवयोर्विशेषः वर्षावधौ नवपुरातन वत्सपालान् दृष्ट्वा विवेकमसृणे द्रुहिणे विमूढे प्रादीदृशः प्रतिनवान् मकुटाङ्गददादि भूषान् चतुर्भुजयुजः सजलाम्बुदाभान् प्रत्येकमेव कमलापरिलालिताङ्गान् भोगीन्द्रभोगशयनान् नयनाभिरामान् लीलानिमीलितदृशः सनकादियोगी व्यासेवितान् कमलभुः भवतो ददर्श नारायणाकृतिम् असङ्ख्यतमां निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोह यावत् एको बभूवित तदा कवलार्धपाणिः नश्यन्मदे तदनु विश्वपतिं मुहुस्त्वां नत्वा च नूतवती दातरि धाम याते पोतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयाधिपविभो परिपाहि रोगात् नारायण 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 कृष्णार्पणमस्तु।